ओम श्री विष्णु अष्टाविंशतिनाम स्तोत्रम्। श्री अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ओम किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ओम किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ओम किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं
मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचिच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वरमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वरमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम्
अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते
सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं
नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति बाधकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च
सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते। ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते।
ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचिच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वरमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति बाधकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते ॐ किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचच्वकेशवः श्रीभगवानुश्च मत्स्यं कूर्मवाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वरमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधसदस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमस्यामेकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते ॐ इति श्रीकृष्णार्जुनसंवादे श्रीविष्णु अष्टाविंशतिनाम स्तोत्रं सम्पूर्णम्। ॐ श्रीविष्णवे नमः।